ओम तत्सद ओम नमो भगवते वासुदेवाय श्रीमद्भागवत महापुराण प्रथमस्कंद अथ प्रथमोध्याय जन्मादितरतस्ताज्ञ स्वरा तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत्सूरय तेजो बारिनृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमात्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वर सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणा निगमकल्पतरुर्गलितं फलं शुकमुखादमृतद्रवसंयुतं युवतभागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे विषयशौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत त एकदातुमुनय प्रातर्हुतहुताग्नयः सत्कृतं सूतमासीनं पप्रच्छुरिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि च नघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः वेत्थत्वं सौम्यतः सर्वं तत्त्वतस्तदनुग्रहा गृह्यो स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसा युष्मन् भवता यद्विनिश्चितम् पुंसामेकान्ततः श्रेयस्तन्नः संशितुमर्हसि प्रायेणाल्पायुषः सख्य कलावस्मिन् युगे जनाः मन्दः सुमन्दमतयो मन्दभाग्यायुपद्रुताः भूरिणि भूरिकर्माणि श्रोतव्यानि विभागशः अतः साधोत्रयः सारं समुद्धृत्य मनीषया ब्रूहीन श्रद्धधानानाम् एनात्मा संप्रसीदति सूतजानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानामर्हस्यङ्गानुवर्णितुं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संश्रुतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमोच्येत यद्विभेति स्वयं भयं यदपादसंशयासूत मुनयः प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्धुन्या को नु सेवया को वा भगवतस्तस्य पुण्यस्तोकेड्यकर्मणः शुद्धिकामो न शृणुया यशः कलिमलापहं तस्य कर्माण्युदाराणि वर्गीतानि सूरिभिः ब्रूहिणः श्रद्धधानानां लीलया दधतः कलाः अथाख्याहि हरिर्धीम नवतारकथा सुभाः लीला विदधता स्वैर मीश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानं स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनादीर्घसत्रेण कथायां सक्षणा हरेः त्वं न सन्दर्शितो धात्रा दुस्तरं निस्थितिर्सतां कलिं सत्त्वहरं पुंसां कर्णधार इवाणवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मणे धर्मवर्मणि
स्वं काष्ठा मधुनो वेते परमहकं शरणं गतः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने प्रथमोत्सवः श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः।